सची पुरन्दराभ्यां नमः माता वृषणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सिद्धिपदसहिताय श्रीमन्महागणाधिपतये नमः अविघ्नमस्तो सुमुखाय नमः सुमुखस्य कदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विक्टो विघ्ननाशो विनायकः ध्वम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानन द्वादशैतानि नामानि य पठे शृणुयादपि विद्यारम्भे विवाहे च परवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नतस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नोपशान्तये अवेव सद्दा सिद्धरथं पूजितो यासुरासुरै जरविघ्नरथ